नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनु ये अन्तरिक्षे ये दिवि तेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वा सूर्यस्य रश्मिषु येषामप्सु सदः कृतं तेभ्यः सर्पेभ्यो नमः या इषवो यातु दानानां ये वा वनस्पतिगुं वृणो ये वा वटेषु शेरते तेभ्यः सर्पेभ्यो नमः इदगुं सर्पेभ्यो हविरस्तु जुष्टम् आश्लेषा येषामनुयन्ति चेतः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्पासो हवमागमिष्टाः ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवी मनुः सञ्चरन्ति येषामाश्लेषा अनुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमज्जुहोमि निगृह्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्राया हि सहस्रयुग् अग्निर्विभ्राष्टिवसनः वायुश्वेतस्य कर्तृकः संवत्सरो विषुवर्णैः नित्यास्ते रुचरास्तव सुब्रह्मण्यो गुं सहस्रशीर्षाय विद्महे विष्णुतल्पाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः।